सुग्रीवः मां प्रेषितवान्। सः त्वया साकं सख्यं कर्तुम् इच्छितवान्। इच्छति। सुग्रीवस्य मन्त्री एषः वाग्भट्टः तथा स्नेहयुक्तः नानृग्वेदविनीतस्य नायजुर्वेदधारिणः नासामवेदविदुषः शक्यमेवं विभाषितुं यः ऋग्वेदे यजुर्वेदे सामवेदे च विद्वान् नास्ति सः एवं भाषितुं न शक्नोति। एषः वानरः बहु उत्तमं सम्भाषयति। अतः अहम् अस्य राजानं सुग्रीवं द्रष्टुमिच्छामि। हे विद्वान्, आवां सुग्रीवस्य गुणान् श्रुतवन्तौ, अतः तं द्रष्टुम् इच्छावः। लक्ष्मणस्य वचनं श्रुत्वा हनुमान् ताभ्यां सख्यं कर्तुम् इच्छितवान्। भवान् किमर्थम् एतत् घोरम् अनुजेन सह आगतवान्? एषः श्रीरामः दशरथस्य ज्येष्ठः पुत्रः, पितृवचननिर्देशानुसारेण वनम् आगतः। श्रीरामस्य पत्नी सीता, अहं रामानुजः लक्ष्मणः। एवम् अतः रामेण सह वयं सर्वे वनवासार्थम् आगतवन्तः। रावणो नाम एकः राक्षसः सीतापहारं कृतवान्। एवम् अन्वेषणसमये धनुः नाम एकः गन्धर्वः एवं मुक्तवान्, वानरराजसुग्रीवः सीताम् अन्वेष्टुं समर्थः अस्ति इति। यः सर्वलोकशक्यः श्रीरामः इति शरण्यः अस्ति, सः इदानीं सुग्रीवस्य साहाय्यम् इच्छति। ईदृशबुद्धिसम्पन्नयोः युवयोः सख्यं कर्तुं सुग्रीवः अदृष्टशाली इति मन्ये, यतोहि सुग्रीवस्य अग्रजः वाली तस्य पत्नी रुमां जहार। अतः तव सुग्रीवाय एव तव सहायम् अपेक्षितः। तदर्थं सुग्रीवस्य समीपं गच्छामः। हनुमान् एषा इत्थं प्रसन्नमुखेन सम्भाषयति चेत् श्रीरामः निश्चयं सुग्रीवस्य कष्टान् परिहरति। तदा आञ्जनेयः भिक्षुरूपं परित्यज्य रामलक्ष्मणौ तस्य स्कन्दयोः आरोप्य ऋषिमुखपर्वतं प्रति गच्छति। धन्यवादः।